श्री गणेशाय नमः। अथ शनि स्तोत्रम्। सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः। छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान्। एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः। एतानि शनि नामानि यः पठेत् प्रयतो नरः तस्याष्टं गतोपेश भवेदेकादश स्थवात्। शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम्। प्रत्यहं प्रातरुत्थाय यः पठेतु शनेः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। ॐ शनैश्चरः स्वधाकारे छाया भूसूर्यनन्दनः। मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः। द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम्। नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः। मर्त्यलोके भवान् प्रीतः संसारजनतारकः। कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मे भवन्ति षण्मात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशेश्चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरं। गोदानं भूमिदानं च यन्नं वस्त्रं च दापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य माहात्म्य राहुप्रीडा विनश्यति। श्रीकेतुस्तोत्रम्। मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतो ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः। पञ्चमः कपिलाक्षस्य षष्ठः कालाग्निसन्निभः। सप्तमो हिमगर्भस्य धूम्रवर्णोऽष्टमस्तथा। नवमः कृतकण्ठस्य दशमः नरपेठगः। एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः। द्वादशैस्ते महाक्रूरा सर्वोपद्रवकारका। पर्वकाले पीडयन्ते दिवाकर निशाकरौ
नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्तीन्वहं भक्त्या तेभ्यः केतुः प्रसीदति कुलुक्थधान्ये विलिख्येत षड्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्येच्च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमा तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्री हनुमद्स्तोत्रम् शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमं तप्तहाटकसङ्कासं नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जी कौपीनकं हेममययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्ककौशैलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्त माञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्कासं सर्वालङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरीशं तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतसे पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कविनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कविवर्यं नमाम्यहं त्रयोदशाक्षररहितं सीतादुःखनिवारणं सुरासुरगणे सर्वे संस्तुतं प्रणमाम्यहम् सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनि नामानि यः पठेत् प्रयतो नरः तस्याष्टं गतोपेश भवेदेकादश स्थवात् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम् प्रत्यहं प्रातरुत्थाय
यः पठेतु शनैः स्तवम् तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। ॐ शनैश्चरः स्वधाकारे छाया भूसूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम्। नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः। मर्त्यलोके भवान् प्रीतः संसारजनतारकः। कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मे भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशेश्चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरम्। गोदानं भूमिदानं च यन्नं वस्त्रं च दापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य माहात्म्य राहुप्रीडा विनश्यति। श्रीकेतुस्तोत्रम्। मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतो ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षस्य षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भस्य धूम्रवर्णोष्टमस्तथा नवमः कृतकण्ठस्य दशमः नरपेठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैस्ते महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ते दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्तीन्वहं भक्त्या तेभ्यः केतुः प्रसीदते कुलुक्थधान्ये विलिख्येत षड्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्येच्च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदम् ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां
कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमा तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्री हनुमद्स्तोत्रम्। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमं तप्तहाटकसङ्कासं नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जी कौपीनकं हेममययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्ककौशैलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तमाञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्कासं सर्वालङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरीशं तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतसे पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहं त्रयोदशाक्षररहितं सीतादुःखनिवारणं शूरासुरगणे सर्वे संस्तुतं प्रणमाम्यहम् सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनि नामानि यः पठेत् प्रयतो नरः तस्याष्टं गतोपेश भवेदेकादश स्थवात् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेतु शनेः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुष्यग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च
वापस्वन्तर्दशासु च। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम्। नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः। मर्त्यलोके भवान् प्रीतः संसारजनतारकः। कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशेश्चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरम्। गोदानं भूमिदानं च यन्नं वस्त्रं च दापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य माहात्म्याद् राहुप्रीडा विनश्यति। श्रीकेतुस्तोत्रम्। मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतो ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षस्य षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भस्य धूम्रवर्णोष्टमस्तथा नवमः कृतकण्ठस्य दशमः नरपेठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशेस्ते महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ते दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्तीन्वहं भक्त्या तेभ्यः केतुः प्रसीदति कुलुक्थधान्ये विलिख्येत षड्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्येच्च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमा तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्री हनुमद्स्तोत्रम्। शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमम् तप्तहाटकसङ्काशं
नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलम् मौञ्जी कौपीनकं हेममययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्ककौशलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तमाञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरीशं तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतसे पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कविनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कविवर्यं नमाम्यहं त्रयोदशाक्षररहितं सीतादुःखनिवारणं शुरासुरगणे सर्वे संस्तुतं प्रणमाम्यहम् सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनि नामानि यः पठेत् प्रयतो नरः तस्याष्टं गतोपेश भवेदेकादशस्थवात् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेतु शनेः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम् ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च श्रीराहुस्तोत्रम् नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम् नमस्ते सर्वभक्षाय घोररूपाय वै नमः त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसारजनतारकः कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मे भवन्ति क्षणमात्रकम् धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः
यस्य स्थाने पंचमेपि षष्ठे चैव तृतीयके दशमेकादशेश्चैव तस्य श्रेयः करोत्यलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम् पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च यन्नं वस्त्रं च दापयेत् सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य माहात्म्य द्राहुप्रीडा विनश्यति। श्रीकेतुस्तोत्रम् मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्र विशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्याद् गुह्यतमं केतो ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षस्य षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भस्य धूम्रवर्णोष्टमस्तथा नवमः कृतकण्ठस्य दशमः नरपेठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशेस्ते महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ते दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्तीन्वहं भक्त्या तेभ्यः केतुः प्रसीदते कुलुक्थधान्ये विलिख्येत षड्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्येच्च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमा तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्रीहनुमद्स्तोत्रम् शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमम् तप्तहाटकसङ्कासं नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जी कौपीनकं हेममययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्ककौशलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्त माञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्तु
राक्षसारिं नमाम्यहम् अचलद्युतिसङ्कासं सर्वालङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरीशं तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतसे पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कविनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कविवर्यं नमाम्यहम् त्रयोदशाक्षररहितं सीतादुःखनिवारणं सुरासुरगणे सर्वे संस्तुतं प्रणमाम्यहम् सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनि नामानि यः पठेत् प्रयतो नरः तस्याष्टं गतोपेश भवेदेकादश स्थवात् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम् प्रत्यहं प्रातरुत्थाय यः पठेतु शनेः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम् ॐ शनैश्चरः स्वधाकारे छाया भूसूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च श्रीराहुस्तोत्रम् नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम् नमस्ते सर्वभक्षाय घोररूपाय वै नमः त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसारजनतारकः कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मे भवन्ति षण्मात्रकम् धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशेश्चैव तस्य श्रेयः करोत्यलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम् पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च यन्नं वस्त्रं च दापयेत् सौवर्णरोप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य माहात्म्य द्राहुप्रीडा विनश्यति। श्रीकृष्णार्पणमस्तु।
केतुस्तोत्रम् मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्र विशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद् गुह्यतमं केतो ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षस्य षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भस्य धूम्रवर्णोष्टमस्तथा नवमः कृतकण्ठस्य दशमः नरपेठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशेस्ते महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ते दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्तीन्वहं भक्त्या तेभ्यः केतुः प्रसीदते कुलुक्थधान्ये विलिख्येत षड्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्येच्च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिः संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमा तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्रीहनुमद्स्तोत्रम् शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमं तप्तहाटकसङ्कासं नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जी कौपीनकं हेममययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्ककौशैलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्त माञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्कासं सर्वालङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरीशं तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतसे पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कविनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं
हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहं त्रयोदशाक्षररहितं सीतादुःखनिवारणं सुरासुरगणे सर्वे संस्तुतं प्रणमाम्यहं सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टं गतोपेश भवेदेकादश स्थवात् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेतु शनेः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम् ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुष्यग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च श्रीराहुस्तोत्रम् नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहं नमस्ते सर्वभक्षाय घोररूपाय वै नमः त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसारजनतारकः कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मे भवन्ति क्षणमात्रकम् धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशेश्चैव तस्य श्रेयः करोत्यलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम् पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च यन्नं वस्त्रं च दापयेत् सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य माहात्म्य द्राहुप्रीडा विनश्यति श्रीकेतुस्तोत्रम् मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम् सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्याद्गुह्यतमं केतो ब्रह्मणा कीर्तितं पुरा आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षस्य षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भस्य धूम्रवर्णोष्टमस्तथा नवमः कृतकण्ठस्य
दशमः नरपेठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैस्ते महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ते दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्तीन्वहं भक्त्या तेभ्यः केतुः प्रसीदते कुलुक्थधान्ये विलिख्येत षड्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्येत् च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमा तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्री हनुमद्स्तोत्रम् शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमं तप्तहाटकसङ्कासं नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जी कौपीनकं हेममययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्ककौशैलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्तमाञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्कासं सर्वालङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरीशं तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतसे पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कविनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कविवर्यं नमाम्यहं त्रयोदशाक्षररहितं सीतादुःखनिवारणं शुरासुरगणे सर्वे संस्तुतं प्रणमाम्यहं सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायाद्गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनि नामानि यः पठेत् प्रयतो नरः
तस्याष्टं गतोपेश भवेदेकादशस्थवात् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम् प्रत्यहं प्रातरुत्थाय यः पठेतु शनेः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। ॐ शनैश्चरः स्वधाकारे छाया भूसूर्यनन्दनः मार्तण्डजो यमः शौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम्। नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः। मर्त्यलोके भवान् प्रीतः संसारजनतारकः। कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मे भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशेश्चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरं। गोदानं भूमिदानं च यन्नं वस्त्रं च दापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य माहात्म्य द्राहुप्रीडा विनश्यति। श्रीकेतुस्तोत्रम्। मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतोः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतो ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षस्य षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भस्य धूम्रवर्णोष्टमस्तथा नवमः कृतकण्ठस्य दशमः नरपेठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैस्ते महाक्रूरा सर्वोपद्रवकारका पर्वकाले पीडयन्ते दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतुरेतन्महात्मनः पठन्तीन्वहं भक्त्या तेभ्यः केतुः प्रसीदते कुलुक्थधान्ये विलिख्येत षड्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्येच्च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः
स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमा तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। श्री हनुमद्स्तोत्रम् शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमं तप्तहाटकसङ्कासं नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जी कौपीनकं हेममययज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्ककौशलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्त माञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्कासं सर्वालङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरीशं तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतसे पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कविनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणं मालामन्त्रात्मकं देवं त्रिवर्णं च चतुर्भुजं पाशाङ्कुशधरं देवं कविवर्यं नमाम्यहम् त्रयोदशाक्षररहितं सीतादुःखनिवारणं सुरासुरगणे सर्वे संस्तुतं प्रणमाम्यहम्।